पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं। सर्वेषां स्वागतम्। इदानीं स्वागतम्। अस्तु अस्तु। इदानीं कोरोना कालः, कोरोना कालकारणात् विद्यालये इदानीं छात्राः न पठन्ति, गृहे एव लघु बालकः बालिका पुत्रः पुत्री दौहित्रः दौहित्री इदानीं गृहे एव सन्ति। अतः मातुः कार्यं किं भवति इत्युक्ते प्रातःकालात् आरभ्य रात्रिपर्यन्तं तू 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 एव वदति। कथम् इति वयं पश्यामः। प्रातःकाले माता वदति पठतु उत्तिष्ठतु, प्रथमं वदति उत्तिष्ठतु, दन्तधावनं करोतु, दन्तधावनं करोतु, देवं नमतु, अनन्तरं चायं पिबतु, चायं पिबतु, खादतु, देहाभ्यासं करोतु, स्नानं करोतु, पठतु, लिखतु, शब्दं न करोतु, न क्रीडतु, सङ्गणकं न पश्यतु, पश्यतु काति एक लघु बालक बालिका भवति चेत् तू तू एव भवति। अर्थः कः? यदा माता पठतु इति वदति, बालकः पठतु पठति, प्रार्थना। इदानीं बालकः पठति, माता वदति किल, बालकः उत्तमबालकः पठति, प्रार्थना। अत्र माता पुत्रः आज्ञा पठतु, गृहपाठं लिखतु। इदानीं एक ज्येष्ठः आगच्छति, तदा माता वदति आगच्छतु, उपविशतु, भवान् उपविशतु, भवान् उत्तिष्ठतु, भवान् क्षीरं पिबतु, भवती आगच्छतु, भवती क्षीरं पिबतु। इदानीं भवती भवान् तत्र प्रार्थना। लघु बालकः पुत्रः चेत् आज्ञा, सेवकः गच्छतु, आनयतु, पेटिकाम् आनयतु, कार्यं करोतु। अत्र तु करोतु पठतु, अत्र द्वयं भवति, प्रार्थनापि भवति, अनन्तरम् आज्ञापि भवति, सन्दर्भानुसृत्य भवति। अत्र सेवकः भवति अथवा पुत्रः भवति पुत्री भवति चेत् अत्र माता आज्ञां ददाति। कदाचित् माता पुत्रं प्रार्थयति अपि। चिन्तयतु, लघुपुत्रः, पुत्रस्य ज्वरः अस्ति, वैद्यः औषधं ददाति, बालकः औषधं न इच्छति, तदा पिबतु पिबतु आज्ञां प्रार्थयति, कृपया पिबतु, भवतः ज्वरः अस्ति, पिबतु, प्रार्थनां करोतु। अतः पुत्रः भवति चेदपि प्रार्थना भवति अथवा आज्ञा भवति। अन्य बालकः गच्छतु, भवान् आगच्छतु, पिता गच्छतु, माता गच्छतु, अध्यापकः गच्छतु, छात्रः गच्छतु, रमेशः गच्छतु। इदानीं क्रीडार्थम् अहं गच्छामि गच्छामि इति वदति, रमेशः गच्छतु, अनन्तरं रमेशः गच्छति। अध्यापकः वदति रमेशः गच्छतु, रमेशः गच्छति। बहिः तिष्ठति एकः छात्रः, आचार्यः वदति उमेशः, तस्य नाम उमेशः, उमेशः आगच्छतु, उमेशः आगच्छति। इदानीं किञ्चित् अभ्यासं कुर्मः वा?
केचन जनाः सामान्यमेव अत्र बालकः पठति अहं पठामि अनन्तरं बालकः पठतु माता वदति बालकः लिखतु बालकः गच्छतु भवान् आगच्छतु भवान् गच्छतु सः पठतु सः गच्छतु एषः उपविशतु एषः सः तिष्ठतु एषः उपविशतु सर्वं यत्र यत्र ती प्रयोगं कुर्मः तत्र कार्यं चलति उपविशति एक कार्यं चलति अहम् उपविशामि कार्यं उपविशतु प्रार्थना एव कदाचित् माता वदति मा क्रीडतु इति बालकः उत्तम बालकः न क्रीडति किन्तु अन्य बालकः क्रीडति अपि कार्यं भिन्नम् अत्र प्रार्थना सर्वदा प्रार्थनानुसारं कार्यं न चलति अतः एक तु आवश्यकं पठतु आगच्छतु सम्भाषणमेव न भवति भवान् कृपया वदतु इदानीं न अवगच्छामि अतः छात्रः अध्यापकं वदति भवान् कृपया वदतु श्लोकं वदतु पाठयतु इदानीं वाक्यानि वदन्तु लघु लघु वाक्यानि उदाहरणार्थं बालकः गच्छतु रमेशः गच्छतु मुरलीधरन् महोदय गायत्री गच्छतु रवीन्द्रन् महोदय प्रयत्नं करोति वा मुरलीधरन् अहं त्वं गच्छतु न न भवान् गच्छतु भवान् गच्छतु बालकः गच्छतु बालकः अध्यापकः गच्छतु तादृशं माता गच्छतु पिता गच्छतु गच्छतु ओके विद्या भगिनी वदतु विद्या दुरैस्वामी भगिनी वदतु विद्या भगिनी श्रूयते वा चित्रा भगिनी वदतु भवती उत्तिष्ठतु भवान् दन्तधावनं करोतु बालिका भोजनं करोतु बालकः अल्प आहारं करोतु उत्तमं बालकः अल्पाहारं उत्तमं तादृशं वाक्यं वदतु उत्तममस्ति चित्रा भगिनी चित्रा वासुदेवन् भगिनी श्लोकं वदतु भवान् गच्छतु रमेशः प्रेषयतु रमेशः आगच्छतु वदतु भगिनि रमेशः आगच्छतु रमेश कला श्रीनिवासन् भगिनी वदति वा सः गच्छतु सः पठतु अध्यापकः गच्छतु सुरेशः लिखतु सुरेश एव अन्य नामपि वदतु गोविन्दः कुप्यति अनन्तरं सर्वदा सुरेश एव चेत् अन्य बालकः कुप्यति एव नाम परिवर्तनमपि करोतु दुरैस्वामी महोदय भवान् प्रयत्नं करोति वा गीता भगिनी किञ्चित् शब्दः श्रूयते माता गच्छतु श्री गणेश मन्दं वदतु बहु शब्दः अस्ति बालकः क्षीरं पिबतु उत्तमम् उत्तमम् उत्तमं श्री गणेश महोदय कोयल उडतु हिरण् कूदतु कूर्दतु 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 उत्तमं गणपति रामन् महोदय छात्रः लिखतु उत्तमं बालकः पठतु पश्यतु चित्रं पश्यतु चित्रं पश्यतु उत्तमं चित्रं पश्यतु पश्यतु कृष्णः गायतु कृष्णः गायतु उत्तमम् उत्तमं
अन्य सहायमपि अस्ति वा? प्राम्प्टिङ्ग् चलति वा? आं महोदय। उत्तमम् उत्तमं सन्तोषः एव महिला जानाति इति सन्तोषः उत्तममेव। लता भगिनी वदति वा? प्रयत्नं करोति वा? भवान् आगच्छतु, भवती पाठं पठतु, पुत्रः न क्रीडतु। उत्तमं, पुत्रः न क्रीडतु। श्रीलता भगिनी। बालिका क्रीडतु, माता पश्यतु। बालिका क्रीडतु, माता पश्यतु, सः गच्छतु। अस्तु, इदानीम् अग्रे गच्छामः। पर्याप्तम्, अग्रे गच्छामः। सः गणेशः, सः कः? किञ्चित् शब्दः श्रूयते, म्यूट् कुर्वन्तु। महोदय म्यूट् कृतवती। सः गणेशः, सः कः? सः गणेशः। शब्द पश्यतु। सः सिंहः, सः कः? सः सिंहः। सः गजः, सः रामकृष्णः, सः गोविन्दः, सः बालकः, सः युवकः, सः गजः, सः कः? शब्दः, अतः सः गजः, सः गजः। सः सिंहः, सः शुनकः, सः कः? सः शुनकः। सः कः? सः अध्यापकः। सः कः? सः छात्रः। सः कः? सः गायकः। गायकः, शुनकः, गजः, सिंहः, अन्ते श्रूयते। अतः सः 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 कः? ईदृशं भवन्तः पश्यन्तु, एक पैटर्न् अस्ति। सः मीनः, सः कः? सः मीनः। सः समुद्रः, अन्यभाषासु सः समुद्रः, सः गोविन्दः न भवति। अत्र सः गोविन्दः, सः अध्यापकः, सः समुद्रः, समुद्रः। सः कः? सः समुद्रः। सः पर्वतः। इदानीं कोऽपि वदतु, पर्वतः। वेदनारायणन् महोदयः प्रयत्नं करोतु। सः कः? सः पर्वतः। उत्तमम् उत्तमं। दण्डः। नारायणन् महोदय। अंजन कुमार महोदय। अग्रे गच्छतु। अन्य कोऽपि? गणेश महोदय, के गणेश महोदय। सः दण्डः, सः कः? सः दण्डः। उत्तमं। शिलाखण्डः। सः कः? शिलाखण्डः। सः कः? सः शिलाखण्डः। दूरे अस्ति, अतः सः शिलाखण्डः। सा बालिका, सः बालकः, सा बालिका, सा बालिका, सा का। अन्ते शब्दः कथमस्ति इति पश्यतु। एक टेम्प्लेट्। सा बालिका, सा का, सा राधा, सा का, सा राधा। पार्वती, सा पार्वती, सा का। अध्यापिका, सा अध्यापिका, सा का, सा का, सा अध्यापिका। सरस्वती, सा का, सा सरस्वती। इदानीम् अजा, सा अजा, सा अजा, सा राधा, सा अध्यापिका, सा विद्या, सा कनका, सा पुष्पा, सा अजा। सा का,
सा अजा, सा सिंही, सा पार्वती, सा लक्ष्मी, सा सिंही। पार्वती सा सिंही। प्रश्नवाक्यं सा का सा सिंही। चटका, सा चटका, सा बालिका, सा चटका, सा उमा, सा रमा। इदानीं लता कोऽपि वदतु। सा का सा लता। उत्तमं। नदी, सा नदी। सा का सा नदी, सा का सा पार्वती, सा का सा नंदिनी, सा नदी। अस्तु अस्तु। मापिका, सा का सा मापिका। सा मापिका, सा गुलिका। संजिका, संजिका। वदतु। संजिका, सा का सा संजिका। सा संजिका। अन्य कोऽपि वदतु। श्री गणेश महोदय, श्री गणेश महोदय। सा संजिका। सा का उत्तमं। सा संजिका। तत् गृहं, तत् किं, तत् गृहं। सः कः, सा का, तत् किं, तत् गृहं। पुष्पं, पुष्पं न दृश्यते वा? पुष्पं यत्र कुत्रापि गतम्। अस्तु, न दृश्यते महोदय। तत् किं, तत् पुष्पम्। इदानीं पुष्पम् आगतम्। आं महोदय। तत् पुष्पं। पर्णं, तत् किं तत् पत्रं। पर्णं, पर्णं पत्रं द्वयमपि समानमेव। पत्रम् अत्र लिखितं पत्रं, तत् पत्रं, तत् पर्णं, समान अर्थः। कन्दुकं, तत् गन्धुकं। प्रश्नवाक्यं तत् किं तत् किं, तत् किं, तत् किं। अस्तु। सुधाखण्डः। इदानीम् अत्र अहं स्क्रीन्शाट् स्टाप् करोमि, अनन्तरम् अत्र आगच्छामः। चषकः, चषकः, कूपिका। अहमेव वदामि। चषकः, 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 चषकाः, चषकः, चषकाः। चमसः, दृश्यते वा? आं महोदय। चमसः, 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 चमसाः, चमसः, चमसाः, चमसः, चमसाः। दन्तकूर्चः, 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 दन्तकूर्चाः, दन्तकूर्चाः, दन्तकूर्चः, दन्तकूर्चाः, दन्तकूर्चाः। विद्युत् कोशः, विद्युत् कोशः, विद्युत् कोशः, विद्युत् कोशाः, विद्युत् कोशः, विद्युत् कोशाः। शिलाखण्डः, शिलाखण्डः,
शिलाखण्डाः शिलाखण्डः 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 शिलाखण्डाः शिलाखण्डाः घट भवन्तः इदानीं वदन्तु घटः सुभद्रा भगिनी कृपया वदतु घटः घटाः तालः सुभद्रा भगिनी वदतु तालाः तालः तालाः दण्डः दण्डाः कंसः कंसाः कंसाः धनस्यूतः धनस्यूताः धनस्यूतः धनस्यूताः स्यूतः स्यूतः स्यूताः दर्पणः दर्पणः दर्पणाः दर्पणः दर्पणाः अग्निपेटिका अहं वदामि इदानीं भवन्तः न वदन्तु अहं वदामि अग्निपेटिका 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 अग्निपेटिकाः अग्निपेटिकाः अग्निपेटिका अग्निपेटिकाः सांद्र सांद्रमुद्रिका सांद्र सांद्रमुद्रिका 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 सांद्रमुद्रिकाः सांद्रमुद्रिका सांद्रमुद्रिकाः पत्रिका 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 पत्रिकाः पत्रिका पत्रिकाः पत्रिका पत्रिकाः कुंजिका कुंजिका कुंजिकाः कुंजिका कुंजिकाः भवन्तः इदानीं वदतु छुरिका छुरिकाः छुरिकाः संदंशिका संदंशिका संदंशिकाः अग्निपेटिका अग्निपेटिकाः पेटिकाः पेटिका पेटिका माला लता बालिका अध्यापिका गायिका गायिकाः इदानीं लेखनी लेखनी लेखनिकाः लेखनी अहं वदामि लेखनी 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 ले अहं वदामि लेखन्यः लेखनी लेखन्यः यदा अहं पाठयामि कृपया भवन्तः मुखं न उद्घाटयन्तु यदा प्रश्नं पृच्छामः तदा एव वाक्यं वदन्तु कृपया लेखनी लेखन्यः लेखनी लेखन्यः लेखन्यः जलकूपी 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 जलकूप्यः जलकूपी जलकूप्यः कूपी कूप्यः क्षीरकूपी क्षीरकूप्यः क्षीरकूपी क्षीरकूप्यः तैलकूपी तैलकूपी तैलकूप्यः
इदानीं भवन्तः वदन्तु द्रोणी गणेशन् महोदय प्रयत्नं करोतु द्रोणी द्रोणिन्यः द्रोण्यः उत्तमं नदी गणपतिराम महोदय नदीयः नदीयः शृणोतु नदी नद्यः मम सम्यक् शृण्वन्तु दोषेण कृपया न वदन्तु नदी नद्यः कूपी कूप्यः रुक्मणी रुक्मण्यः गृहिणी गृहिण्यः गृहिणी गृहिण्यः भगिनी वदतु चित्रा भगिनी वदति आम् भगिन्यः भगिनी भगिन्यः पार्वती पार्वत्यः पार्वती पार्वत्यः पार्वत्यः उत्तमं पुस्तकं पुस्तकम् अहमेव वदामि यदा अहं वदामि कृपया भवन्तः न वदन्तु म्यूट् मध्ये सर्वे कृपया पुस्तकं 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 पुस्तकानि पुस्तकं पुस्तकानि कन्दुकं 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 कन्दुकानि कन्दुकानि कन्दुकं कन्दुकानि कन्दुकानि कन्दुकं कन्दुकानि पर्णं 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 पर्णानि पर्णं पर्णानि पुस्तकं पुस्तकानि दन्तपेनकं दन्तपेनकं दन्तपेनकानि दन्तपेनकं दन्तपेनकानि मम एक आपणः अस्ति दन्तपेनक पश्यतु कति दन्तपेनकानि दन्तपेनकं दन्तपेनकानि कंकणं कंकणं कंकणानि कंकणं कंकणानि कंकणं कंकणानि उपनेत्रम् उपनेत्रम् उपनेत्राणि उपनेत्राणि पुष्पं पुष्पाणि पुष्पं पुष्पाणि कंकतं कंकतानि कंकतं कंकतानि भवन्तः वदतु इदानीं मन्दिरं बालाजी सम्पत् महोदय चित्रा भगिनी मन्दिरं चित्रा मन्दिराणि उत्तमं मन्दिरं मन्दिराणि भवनं भवनानि भवनानि अन्य पर्यायरीत्या एकः एव सर्वं न वदेत् कृपया महोदय भवती पृच्छतु उत्तकुमार महोदय प्रयत्नं करोति वा गृहं गृहाणि भवनं गणेशन् महोदय भवनानि आम् भवनानि नक्षत्राणि न न गणेशन् महोदय इदानीं यस्य नाम उच्चारणं भवति सः एव वदति पीजी गणेशन् महोदय गृहिणी गृहिण्यः न न महोदय अहं यत् वदामि तत् एव वदतु महोदय कृपया शृण्वन्तु नक्षत्रं नक्षत्राणि तावदेव अन्य किमपि न वदतु
कृपया सर्वेषाम् अभ्यासः भवतु। रवीन्द्रन् महोदय। पात्रं पात्राणि सम्यक्। तिलकं वदतु महोदय। சாரி சொல்லுங்க சார். ரவீந்திரன் மहोदय वदतु। என்ன பாத்திரம் திலகம் திலகாணி திலகாணி तिलकं तिलकानि तिलकानि पात्रं पात्राणि पात्रं पात्राणि पात्राणि मन्दिरं मन्दिराणि मन्दिराणि भवनं भवनानि पुस्तकं पुस्तकानि पत्रं पत्राणि पर्णं पर्णानि करव्यजनं करव्यजनं। श्वेता भगिनी श्वेता चंद्रमौली कृपया वदतु। करव्यजनानि करव्यजनं करव्यजनानि उत्तमम्। कंडोलः दुरैस्वामी महोदय। कंडोलानि नाम न कंडोलः कंडोलाः कंडोलानि कंडोलाः कंडोलः कंडोलाः बालकः बालकाः कंडोलः कंडोलाः। हरि महोदय कृपया वदतु। स्यूतः हरि महोदय। हरिणी भगिनी वदतु। स्यूताः स्यूतः स्यूताः। दन्तकूचः सुभद्रा भगिनी सुभद्रा। दन्तकूचाः दन्तकूचाः। पाञ्चालिका पाञ्चालिकाः पाञ्चालिकाः। छुरिका छुरिकाः। अन्य मुरलीधरन् महोदय। एका एव न भवतु, सर्वेषां टर्न् भवतु। मुरलीधरन् महोदय। आभरणपेटिका आभरणपेटिका आभरणम् अस्ति अत्र आभरणपेटिका आभरणपेटिकाः आभरणपेटिकाः। नागलक्ष्मी भगिनी। कुञ्जिका कुञ्जिकाः। संदंशिका श्वेता चंद्रमौली। श्वेता चंद्रमौली। विद्या भगिनी वदतु। संदंशिकाः संदंशिकाः। लेखनी गीता भगिनी वदतु। गीता भगिनी वद। लेखन्या लेखन्यः एकवारं शृणोतु। लेखनी लेखन्यः। लेखनी लेखन्यः। उत्तमम्। अंकनी स्वातिश्री भगिनी। अंकनी अंकनी अंकन्याः अंकन्यः अंकन्यः। सर्वा कृपया शृण्वन्तु। एकैकशब्दस्य एक बलम् अस्ति। अंकनी अंकन्यः अंकन्यः। अन्य कोऽपि वदतु। वेदनारायणन् महोदय। घटी घटी घट्यः घट्यः। उत्तमं। घटी घट्यः। तैलकूपी लता भगिनी। गणेशन् महोदय। तैलकूप्यः। आम् तैलकूप्यः। तैलकूप्यः। जलकूपी जलकूप्यः। अन्य एकैक वदतु। समानम् एक एव परिवर्तनं भवतु। सर्वेषां मुख उद्घाटनं भवतु। लक्ष्मी भगिनी वदतु। इदानीं क्षीरकूपी जलकूप्यः। अस्तु इदानीं क्षीरकूपी। लक्ष्मी भगिनी। सुन्दरकुमारी भगिनी कृपया वदतु। क्षीरकूपी क्षीरकूप्याः। क्षीरकूप्यः।
क्षीरकूप्याग न अशुद्धं क्षीरकू एकवारं शृणोतु भगिनि क्षीरकूप्यः वदतु क्षीरकूप्यग उत्तमं क्षीरकूप्यः जलकूप्यः जलकूपी जलकूप्यः नदी नद्यः मास्तु कालक्रमेण सर्वं सम्यक् भवति वा नदी नद्यः पार्वती पार्वत्यः कुमारी कुमार्यः एकनिमिषं शृणोतु पुत्री पुत्र्यः गृहिणी गृहिण्यः जननी जनन्यः बहु शब्दरटनं करोमि सर्वदा कृपया शृण्वन्तु कालक्रमेण सर्वं सम्यक् भवति इदानीं पुस्तकं मुत्तुकुमार महोदय पुस्तकानि उत्तमं फलं उषा भगिनी पुनः वदतु महोदय न श्रूयते फलानि फलानि उत्तमम् इदानीमेव श्रूयते कङ्कतं गणेशन् महोदय कङ्कतं कङ्कतानि एतत् किम् चित्रा भगिनी कङ्कणं कङ्कणानि कङ्कणं कङ्कणानि उत्तमम् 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 अंजनकुमार वदतु उपनेत्रम् उपनेत्राणि उपनेत्राणि उत्तमम् उपनेत्रम् उपनेत्राणि अंजन कुमार महोदय पत्रं पत्राणि पत्रं पर्णानि पर्णं पर्णानि द्वयमपि शुद्धं पर्णं पर्णानि पत्रं पत्राणि करव्यजनम् अंजन कुमार महोदय प्रयत्नं करोति वा विषयक अंजन कुमार महोदय करव्यजनं करव्यजानि करव्यजनानि करव्यजनं करव्यजनानि वदतु भगिनि व्यजनं व्यजनानि व्यजनं व्यजनानि करव्यजनं करव्यजनानि करव्यजनं करव्यजनानि इदानीं पश्यतु सः बालकः वयं जानीमः एव सः कः सः बालकः ते बालकाः सः बालकः ते बालकाः सम्यक् शृण्वन्तु सः बालकः सः बालकः सः बालकः सः बालकः ते बालकाः एषः बालकः समीपे अस्ति एषः बालकः एषः बालकः एषः बालकः एषः बालकः एषः बालकः एते बालकाः एते बालकाः सः सिंहः सः कः सः सिंहः ते सिंहाः ते के प्रश्नवाक्यं ते के ते सिंहाः एषः सिंहः एषः कः एषः सिंहः एते सिंहाः एते के एते सिंहाः सः वृक्षः सः श्रीनिवासः सः मुत्तुकुमारः सः गायकः सः सिंहः सः वृक्षः संस्कृते तादृशमस्ति सः वृक्षः ते वृक्षाः ते के ते वृक्षाः सः कः ते के एषः कः एते के एषः वृक्षः एषः कः एते वृक्षाः प्रश्नवाक्यं एते के इदानीं कोऽपि वदतु
सुधाखण्डः वेदनारायणन् महोदय कृपया वदतु। சொல்லுங்க. सुधाखण्डः सः सुधाखण्डः उत्तमं सः ते सुधाखण्डः सुधाखण्डाः इदानीम् अत्र चित्रं पश्यतु आगतं ते सुधाखण्डाः सुधाखण्डाः प्रश्नवाक्यं किं सः खण्डः न न सः सुधाखण्डः सः कः न न सः इदानीम् कः? एकनिमिषं शृणोतु ते सुधाखण्डाः प्रश्नं के सुधाखण्डाः अथवा के ते सुधाखण्डाः? के ते के ते के के एषः सुधाखण्डः एते सुधाखण्डाः प्रश्नवाक्यं एते के एते के एते के अन्य कोऽपि वदतु इदानीं विद्याधुरैस्वामी भगिनी। शिलाखण्डः क्षम्यतां इदानीं दृश्यते वा आं महोदय आं महोदय आम् उत्तमम् दृश्ये एषः शिलाखण्डः एषः शिलाखण्डः एते शिलाखण्डाः एते शिलाखण्डाः प्रश्नवाक्यं एते के एते के एते के एते शिलाखण्डाः एते शिलाखण्डाः சுதாகண்டா இமேஜ் பார்க்கல அது किं சுதாகண்டா இமேஜ் பார்க்க முடியல इदानीं सर्वं द्रष्टुं शक्नुमः एकैकम् आरम्भतः करोमि वृक्षगतो वयं जानीमः एव तत् चित्रस्य न आवश्यकता सुधाखण्डः सुधाखण्डः सः सुधाखण्डः ते सुधाखण्डाः विद्यालयेषु सुधाखण्डेन लिखन्ति किल सुधाखण्डः सुधाखण्डाः एषः सुधाखण्डः एते सुधाखण्डाः एते के एते सुधाखण्डाः शिलाखण्डः शिलाखण्डः शिलाखण्डाः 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 सः शिलाखण्डः ते शिलाखण्डाः सः शिलाखण्डः ते शिलाखण्डाः ते के ते शिलाखण्डाः सः कः सः शिलाखण्डः सः कः सः शिलाखण्डः ते के ते शिलाखण्डाः एषः शिलाखण्डः एषः कः एषः शिलाखण्डः एते के एते शिलाखण्डाः एते के एते शिलाखण्डाः इदानीं वदतु दण्डः वदतु कोऽपि वदतु मुरलीधरन् महोदय हरिणी भगिनी ये छग दण्डः सः दण्डः दण्डः तावदेव सः दण्डः सः दण्डः उत्तमं सः कः प्रश्नवाक्यं सः कः सः कः सः दण्डः इदानीं वदतु दण्डाः ते दण्डाः के दण्डः दण्डाः दण्डाः ते दण्डाः ते दण्डाः ते के एते न ते ते के ते के एते न एते न जी कृपया शृणोतु ते के ते के ते दण्डाः ते दण्डाः उत्तमम् इदानीम् अन्य कोऽपि वदतु हरिणी भगिनी दण्डः एषः दण्डः एषः दण्डः एषः दण्डः प्रश्नवाक्यम् एषः कः उत्तमम् एषः दण्डः एते दण्डाः एते के एते दण्डाः उत्तमम् उत्तमम् अन्य कोऽपि वदतु लक्ष्मी भगिनी एतत् महिला लक्ष्मी भगिनी वदतु सा का उत्तमं सा का उत्तरं वदतु सा का सा महिला सा महिला उत्तममेव तावत् पर्याप्तं सा महिला ताः महिलाः इदानीम् अहं वदामि भवती कृपया न वदतु सा महिला ताः महिलाः सः पुरुषः ते पुरुषाः
सः बालकः ते बालकाः सः युवकः ते युवकाः ते के ते युवकाः सा महिला सा का सा महिला ताः महिलाः ताः काः ताः महिलाः एषा महिला एषा का एषा महिला एताः महिलाः एताः काः एताः महिलाः इदानीं वदतु लता कोमलवल्ली भगिनी सा लता सा का सा लता उत्तमं ते लताय न कृपया अन्यवाक्यं न वदतु दोषेण न वदतु इदानीं यत् चित्रमस्ति तदेव वदतु अनन्तरम् अग्रिमचित्रं दर्शयामि तदा एव वदतु कृपया नो चेत् दोषः भवति इदानीं सा लता उत्तमम् इदानीं ताः लताः ताः लताः ताः काः लताः ताः लताः ताः लताः ताः काः ताः लताः ताः काः उत्तमम् इदानीम् अन्य कोऽपि बालाजी महोदय अन्य कोऽपि बालाजी महोदय अंजन कुमार महोदय एषा लता प्रश्नवाक्यं न इदानीं प्रश्नवाक्यं किम् एषा लता प्रश्नवाक्यं वदतु एषा का एषा लता एषा का एषा लता अन्य कोऽपि वदतु कल्याणी भगिनी एताः लताः प्रश्नवाक्यं एताः कः काः काः एताः काः एताः लताः एताः काः सा मापिका मापिका इदानीं प्रश्नवाक्यं वदतु गणपति रामन् महोदय मापिका सा का सा मापिका उत्तमं सा का सा मापिका इदानीं मापिकाः वदतु किं वक्तव्यं पश्यतु दूरे ताः मापिकाः उत्तमं ताः मापिकाः प्रश्नवाक्यं ताः काः उत्तमं ताः काः ताः मापिकाः मापिका इदानीं समीपे अस्ति वदतु सुभद्रा भगिनी एषा का एषा मापिका उत्तमम् एताः काः एताः काः एताः मापिकाः एताः मापिकाः सा जलकूपी सा जलकूपी ताः जलकूप्यः कृपया शृण्वन्तु ताः जलकूप्यः ताः जलकूप्यः ताः काः लक्ष्मी भगिनी वदतु साल जलकूप्यः ताः जलकूप्यः वदतु अन्य कोऽपि लक्ष्मी कोमलवल्ली भगिनी न एतत् प्रथमं भगिनी अत्र चित्रमस्ति वदतु तद् अनन्तरम् अग्रे गच्छामः एषा जलकूपी एषा का उत्तमम् एषा जलकूपी उत्तमम् इदानीं एताः जलकूप्यः एताः काः एताः जलकूप्यः उत्तमम् अन्य कोऽपि एक बालकः वदति तरुण तरुण वदति इदानीं
करुण वदति वा महोदय? करुण एषा लेखनी लेखनी एषा लेखनी प्रश्नवाक्यं न प्रश्नवाक्यं किम्? एषा का एषा लेखनी। अन्य कोऽपि वदतु इदानीं। एषाः लेखनी महोदय। एषाः लेखन्यः एताः लेखन्यः एताः एताः लेखन्यः लेखन्यः एषा लेखनी एताः लेखन्यः एताः काः प्रश्नवाक्यम् एताः लेखन्यः एताः लेखन्यः अस्तु एषा रवीन्द्रन् महोदय। एषा अङ्कनी एषा का एषा अङ्कनी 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 एषा अङ्कनी एषा का एषा का एताः काः एताः काः उत्तरं वदतु। एताः अङ्कन्यः तत् पुष्पं दूरे अस्ति तत् पुष्पं तत् पुष्पं तत् किं तत् पुष्पं तत् किं तानि पुष्पाणि तत् पुष्पं तानि पुष्पाणि तानि कानि प्रश्नवाक्यं तानि कानि तानि पुष्पाणि एतत् पुष्पम् एतानि पुष्पाणि एतत् पुष्पम् एतानि पुष्पाणि प्रश्नवाक्यम् एतानि कानि एतानि कानि एतानि पुष्पाणि कन्दुकं वदतु श्वेता भगिनी। तत् कन्दुकं प्रश्नवाक्यं तत् कानि तत् किं तत् किं तत् किं कन्दुकं तत् किं तत् कन्दुकम् इदानीं तत् कन्दुकं तत् किम् इदानीं पश्यतु तानि कन्दुकानि तानि कानि तानि कानि उत्तमम् उत्तमं तानि कन्दुकानि उत्तमम् अन्य कोऽपि वदतु इदानीं। करुण महोदय। करुण एतत् पुस्तकम् एतत् प्रश्नवाक्यं तत् किम् एतत् किम् एतत् पुस्तकम् एतत् किम् एतत् किम् वदतु अन्य कोऽपि वदतु अथवा कोमलवल्ली भगिनी वदतु। एतानि पुस्तकानि एतानि पुस्तकानि प्रश्नवाक्यम् एतानि पुस्तकानि एतानि कानि एतानि पुस्तकानि उत्तमम् एतत् किं कङ्कतम् एतत् प्रश्नवाक्यं किम् एतत् कन्दुकम् एतत् किम् एतत् कङ्कतं कङ्कतम् एतत् किम् इदानीम् एतानि कङ्कतानि एतानि कानि अत्र शब्दः पश्यतु अन्ते एतानि कङ्कतानि एतानि कानि शब्द एक शब्द समान शब्दः गच्छति किल अस्तु इदानीं वयं किं कुर्मः अत्र सम्भाषणं पश्यामः वा भगिनि? आं महोदय। इदानीम् आह्वयतु सम्भाषणप्रदर्शिनी भवतु। नाम आह्वयतु भगिनि। आं महोदय। विद्यालक्ष्मी भगिनी गायत्री भगिनी कृपया। नमस्ते। नमस्ते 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 महोदय। नमस्ते मम नाम गायत्री नन्दिनी। अहं विद्यालक्ष्मी भगिन्या सह अस्ति नास्ति पदम् उपयुज्य एकं लघु नाटकं प्रदर्शयामि। सा ग्राहिका
एकनिमिषं भवत्याः मुखम् अधः अस्ति इदानीं भवती पाठयति किञ्चित् मुखम् उपरि आगच्छेत् केमरा अड्जस्ट् करोतु भवत्याः सम्यक् अस्ति इदानीं प्रदर्शयामि सः ग्राहिका अस्ति अहम् एक भोजनशालायां कार्यं कर्तुं सेविका अस्मि ओ भवती सेविका उत्तमम् उत्तमम् भोजनशाला सेविका अस्तु नाटकम् आरम्भं कुर्मः आम् आं भगिनि बुभुक्षा अस्ति किमपि खादितुं शक्नोति वा भोजनशाला अस्ति तत्र गत्वा खादामि कोऽपि अस्ति वा आगच्छतु भगिनी आगच्छतु आगच्छतु अत्र शुद्धम् अस्ति उपविशतु उपविशामि किम् अस्ति वदतु बुभुक्षा अस्ति सर्वम् अस्ति भगिनी सर्वम् अस्ति वा इड्ली अस्ति वा अस्ति भगिनी उष्ण उष्ण इड्ली अस्ति बुभुक्षा आनयतु आनयतु इड्लीम् आनयतु इदानीमेव आनयामि स्वीकरोतु उष्णम् उष्णम् इड्ली स्वीकरोतु इड्ली अस्ति इड्ली चट्नी कुत्र भगिनी इड्ली अस्ति चट्नी नास्ति वा इड्ली अस्ति चट्नी नास्ति कथं खादामि चट्नी इड्ली न आवश्यकम् किम् अस्ति वदतु उष्ण उष्ण दोशा अस्ति भगिनी दोशा अस्ति वा आनयतु इदानीमेव आनयामि स्वीकरोतु उष्ण उष्ण दोशां स्वीकरोतु दोशा अस्ति वा अहं खादामि दोशा अस्ति क्वथितं कुत्र भगिनी दोशा अस्ति क्वथितं नास्ति दोशा अस्ति क्वथितं नास्ति कथं खादामि दोशा नावश्यकं बुभुक्षा किम् अस्ति भगिनी उष्ण उष्ण पूरिका अस्ति आवश्यं किम् पूरिका आनयतु इदानीमेव आनयामि स्वीकरोतु उष्ण उष्ण पूरिकां स्वीकरोतु पूरिका अस्ति वा मसाला कुत्र पूरिका अस्ति मसाला भगिनी पूरिका अस्ति मसाला नास्ति पूरिका अस्ति मसाला नास्ति किम् अस्ति भगिनी किम् अस्ति इड्ली अस्ति चट्नी नास्ति दोशा अस्ति क्वथितं नास्ति पूरिका अस्ति मसाला नास्ति कथं खादामि भगिनी उष्ण उष्ण काफीम् अस्ति आनयामि किम् अस्ति वा समीचीनं काफीम् अस्ति आनयतु अहं पिबामि इदानीमेव आनयामि स्वीकरोतु उष्ण उष्ण काफीं स्वीकरोतु काफी सम्यक् काफी पिबामि काफीमस्ति शर्करा नास्ति शर्करा कुत्र भगिनी काफीम् अस्ति शर्करा नास्ति कथं पिबामि कृष्ण कथं पिबामि काफी अस्ति शर्करा नास्ति भगिनी कथं पिबामि तालः अस्ति वा भोजनशाला तालः अस्ति भगिनी किमर्थं भवती तालः खादितुं शक्नोति वा किमपि नास्ति किमर्थं भोजनशालां चालयति अहं कीलयामि तालम् आनयतु
स्वीकरोतु भगिनी तालः स्वीकरोतु तालः अस्ति कुञ्चिका कुत्र भगिनी तालः अस्ति कुञ्चिका नास्ति तालः अस्ति कुञ्चिका नास्ति अहम् अन्यत्र गच्छामि तिष्ठतु भगिनी तिष्ठतु किञ्चित् टिप्स् ददातु भगिनी आवश्यकं वा टिप्स् स्यूतं ददामि स्वीकरोतु अस्तु भगिनी अस्तु भगिनी स्यूतम् अस्ति धनं नास्ति स्यूतमस्ति धनं नास्ति बहु सम्यक् प्रथमवारं एक नाटकं वयं जालद्वारा पश्यामः भिन्न भिन्न गृहे महिलाः सन्ति तथापि नाटकं बहु उत्कृष्टं सम्यक् कृतवन्तः करताडनं कुर्मः धन्यवादः इदानीम् अहं अस्तु उत्तमम् एतद् बृहत् करोमि भवान् बालकः अत्र चित्रं पश्यतु भवान् बालकः भवन्तः बालकाः भवान् कः भवान् बालकः भवन्तः के भवन्तः बालकाः भवान् वैद्यः भवान् कः भवान् वैद्यः भवन्तः वैद्याः भवन्तः के भवन्तः वैद्याः भवान् वैद्यः भवन्तः वैद्याः भवान् गायकः भवान् कः भवान् गायकः भवन्तः गायकाः भवान् आचार्यः भवान् कः भवान् आचार्य भवान् आचार्य भवन्तः आचार्याः भवती बालिका भवती बालिका भवती बालिका भवत्यः बालिकाः भवान् बालकः भवन्तः बालकाः भवान् युवकः भवन्तः युवकाः भवती बालिका भवत्यः बालिकाः भवती गृहिणी भवत्यः गृहिण्यः भवती अनुजा भवत्यः अनुजाः भवती सेविका भवत्यः सेविकाः भवान् सेवकः भवन्तः सेवकाः भवान् सेवकः भवन्तः सेवकाः भवती सेविका भवत्यः सेविकाः भवती वैद्या भवत्यः वैद्याः भवती का भवती वैद्या भवत्यः काः भवत्यः वैद्याः भवती शिक्षिका भवत्यः शिक्षिकाः इदानीं वदतु गायिका भवती गायिका भवत्यः गायिकाः उत्तमम् इदानीं तत् पूर्वं इदानीं भवती गृहिणी वदतु वाक्यं द्वयं वदतु भवती गृहिणी भवत्यः गृहिण्याः भवत्यः गृहिण्यः भवती गृहिणी भवत्यः गृहिण्यः भवती नर्तकी अन्य कोऽपि वदतु विद्या भगिनी वदतु विद्या दुरैस्वामी भवती नर्तकी भवत्यः नर्त्याः
नर्तक्यः भवती नर्तकी भवत्यः नर्तक्यः भवान् नर्तकः वदतु अन्य कोऽपि कोमलवल्ली भगिनी गायत्री भगिनी वदति वा गायत्री भगिनी कोऽपि वदतु वदतु भवान् नर्तकः भवन्तः भवान् नर्तकः भवन्तः नर्तकाः अध्यापकः मुरलीधरन् महोदय अन्य कोऽपि वदतु भवान् मुरलीधरन् महोदय भवान् अध्यापकः भवन्तः अध्यापिकाः इदानीं स्क्रीन् दृश्यते वा आं महोदय गायिका भवान् भवन्तः भवती भवत्यः भवती भवत्यः अहं बालकः वयं बालकाः अहं शिक्षकः वयं शिक्षकाः अहं देशभक्तः वयं देशभक्ताः अहं बालिका वयं बालिकाः अहं गायिका वयं गायिकाः अहं नर्तकी वयं नर्तक्यः अहं गृहिणी वयं गृहिण्यः अहं वयं अहं अत्र वैद्यः वदतु अहं वैद्यः चित्रा भगिनी अहं वैद्यः उत्तमम् अनन्तरम् अत्र अध्यापिका रवीन्द्रन् महोदय अन्य कोऽपि वदतु रवीन्द्रन् महोदय अहं वैद्यः युवां वैद्याः वयं वयं वैद्याः वयं वैद्याः अहं वैद्यः वयं वैद्याः अहं देशभक्तः सुभद्रा भगिनी वदतु अहं देशभक्तः अहं देशभक्तः वयं देशभक्ताः वयं देशभक्ताः अनन्तरम् अहं गृहिणी गणेशन् महोदय अन्य कोऽपि गणेश महोदय अहं गृहिणी पृच्छामि एकं महिलां पृच्छतु अहं गृहिणी वयं गृहिण्यः गृहिणी गृहिण्यः अहं गायिका वयं गायिकाः अहं गायिका वयं गायिकाः अहं नर्तकी हरिणी भगिनी वदतु नर्तकी वयं वयं नर्तक्यः अहं नर्तकी वयं नर्तक्यः अहम् अध्यापिका वयम् अध्यापिकाः अहं रामभक्तः कोऽपि वदतु वयं रामभक्ताः वयं रामभक्ताः अहं चित्रकारी अहं चित्रकारी वयं चित्रकार्यः वयं चित्रकार्यः अहं चित्रकारी वयं चित्रकार्यः उत्तमम् आं महोदय चषकः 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 अस्ति चषकः अस्ति चषकाः सन्ति चषकः चषकाः सन्ति चषकः अस्ति चषकाः सन्ति चमसः चमसः अस्ति चमसाः सन्ति चमसः अस्ति चमसाः
सन्ति शिला विद्युत् कोशः अस्ति विद्युत् कोशाः सन्ति बालकः अस्ति बालकाः सन्ति दन्तकूर्चः अस्ति दन्तकूर्चाः सन्ति दन्तकूर्चः अस्ति दन्तकूर्चाः सन्ति युवकः अस्ति युवकाः सन्ति शिक्षकः अस्ति शिक्षकाः सन्ति पुरुषः वदतु गोविंद महोदय पुरुषः अस्ति पुरुषाः सन्ति नारायणन महोदय वैद्यः नारायणन महोदय वैद्यः अस्ति वैद्याः सन्ति लक्ष्मी भगिनी कृपया सर्वेषां कृते चान्स ददातु எல்லாரும் பார்ட்டிசிபேட் பண்ண விடுங்க ப்ளீஸ் सर्वे उद्घाटयन्तु सर्वेषाम् एक चान्स भवतु आम् आम् चषकः नारायणन महोदय चषकाः सन्ति उत्तमं चषकः अस्ति चषकाः सन्ति गणेशन महोदय वेदनारायणन महोदय कंसः अस्ति कंसाः सन्ति कंसः अस्ति कंसाः सन्ति उत्तमं मापिका करुण महोदय करुण वदतु मापिका अस्ति मापिका अस्ति मापिकाः सन्ति मापिका अस्ति मापिकाः सन्ति सम्यक् सान्द्रमुद्रिका कोमलवल्ली भगिनी सान्द्रमुद्रिका चान्द्रमुद्रिका अस्ति सान्द्रमुद्रिकाः सन्ति सान्द्रमुद्रिका अस्ति सान्द्रमुद्रिकाः सन्ति पत्रिका पत्रिकाः अस्ति पत्रिकाः सन्ति पत्रिका अस्ति पत्रिकाः सन्ति पत्रिका अस्ति पत्रिकाः सन्ति इदानीं कूपी दुरैस्वामी महोदय कूपिका अस्ति कूपिकाः सन्ति कूपिका न दोषः भगिनी एकवारं शृणोतु कृपया शृणोतु अनन्तरं वदतु कूपी अस्ति कूप्यः सन्ति कूपी अस्ति कूप्यः सन्ति इदानीं दुरैस्वामी महोदय स्थालिका कङ्गणम् अस्ति न इदानीं स्थालिका इदानीं अहं दर्शयामि किल एतद् दृश्यते किल दर्शन नाम स्थालिका तालिका अस्ति तालिकाः सन्ति तालिकाः सन्ति तालिका अस्ति तालिकाः सन्ति तालिका अस्ति तालिकाः सन्ति इदानीं अन्य कोऽपि वदतु गणेश महोदय पुस्तकं गणेश महोदय पुस्तकम् अस्ति पुस्तकानि सन्ति पुस्तकम् अस्ति पुस्तकानि सन्ति कङ्कणं बालाजी सम्पत् महोदय अस्ति कङ्कणाः सन्ति कङ्कणानि सन्ति कङ्कणम् अस्ति
कङ्कणानि सन्ति कङ्कणानि सन्ति महोदय विजि भगिनी आगतवती भवतु भवतु उत्तममेव दन्तपेनकं दन्तपेनकम् अस्ति गायत्री भगिनी वदतु दन्तपेनकानि सन्ति उत्तमं दन्तपेनकानि सन्ति इदानीं चमसः चमसाः स्थालिका स्थालिकाः कूपी कूप्यः कूपी कूप्यः नदी नद्यः लेखनी लेखन्यः अङ्कनी अङ्कन्यः अन्य कोऽपि वदतु नदी अस्ति नद्यः सन्ति उत्तमं शीघ्रं गणेशन् महोदय पात्रं हस्ति पात्राणि सन्ति उत्तमम् उत्तमं नारायणन् महोदय पुरुषः अस्ति भवनानि सन्ति भवनानि सन्ति भवनम् अस्ति भवनानि सन्ति पुरुषः अस्ति पुरुषाः सन्ति उत्तमम् उपनेत्रम् अस्ति उपनेत्राणि सन्ति उत्तमम् इदानीं भवन्तः सर्वे पण्डिताः एव करदीपम् अस्ति करदीपम् अस्ति करदीपानि सन्ति न न न करदीपः अस्ति करदीपाः सन्ति करदीपः करदीपः अस्ति करदीपाः सन्ति उत्तमम् अन्य आभरणपेटिकाः सन्ति आभरणपेटिका अस्ति आभरणपेटिकाः सन्ति उत्तमं शीघ्रम् इदानीं पश्यतु भवन्तः सर्वे संस्कृतं वदन्ति इदानीं महान् सन्तोषविषयः
दूरवाणी अस्ति दूरवाण्यः सन्ति तदेव इतः परम् अर्घः न आवश्यकम् इति चिन्तयामि उपनेत्रम् अस्ति नेत्राणि उपनेत्रम् अस्ति उपनेत्राणि सन्ति अन्य स्वातिश्री भगिनी वदतु जी वदतु अङ्कानि अस्ति पर्वतम् अस्ति पर्वतानि सन्ति न न न पर्वतः अस्ति पर्वताः सन्ति पर्वतः अस्ति पर्वताः सन्ति अङ्कानि अस्ति अङ्कन्याः सन्ति अङ्कन्यः अङ्कानि अस्ति अङ्कन्यः सन्ति अङ्कन्यः सन्ति बहु सम्यक् भवन्तः शीघ्रं गृहीतवन्तः उत्तमम् अन्ये किमपि लघुवाक्यं कन्दुकम् अस्ति वदतु गृहम् अस्ति वदतु दन्तपेनकानि सन्ति दन्तपेनकम् अस्ति दन्तपेनकानि सन्ति स्नानपेनकम् अस्ति स्नानपेनकानि सन्ति पात्रपेनकम् अस्ति पात्रपेनकानि सन्ति वस्त्रपेनकम् अस्ति वस्त्रपेनकानि सन्ति दन्तपेनकं पात्रपेनकं वस्त्रपेनकम् इदानीं पेनकानि एव अस्तु अन्य शुनकः अस्ति शुनकाः न सन्ति शुनकाः सन्ति शुनकः अस्ति शुनकाः सन्ति हरिणी भगिनी वदतु घटी अस्ति घट्यः सन्ति उत्तमं घटी अस्ति घट्यः सन्ति विद्या भगिनी वदतु विद्या दुरैस्वामी भगिनी वदतु उत्तमं पुनः वदतु जि एकनिमिषं फलम् एकम् उक्तवान् किल एकवारं वदतु तद् फलम् अस्ति फलानि सन्ति उत्तमं फलम् अस्ति फलानि सन्ति अन्य गुलिका सङ्गणकयन्त्रम् अस्ति सङ्गणकयन्त्राणि सन्ति उत्तमं सङ्गणकयन्त्रम् अस्ति सङ्गणकयन्त्राणि सन्ति अनन्तरं गुलिका दण्डधूपं गुलिकाम् अस्ति गुलिकाः सन्ति गुलिका अस्ति गुलिकाः सन्ति अनन्तरं कोऽपि उक्तवान् दण्डदीपः दण्डदीपः वदतु मूषिकः अस्ति मूषिकाः सन्ति का अस्ति मूषिकः अस्ति मूषकः वा मूषकः अस्ति मूषकाः सन्ति गजः अस्ति गजाः सन्ति अजः अस्ति अजाः सन्ति तादृशं कल्पनां करोतु वाक्यं वदन्तु इतोपि एकनिमिषमेव अस्ति सन्ति पत्रिकाः सन्ति पत्रिका अस्ति पत्रिकाः सन्ति उत्तमम् आसन्दः अस्ति आसन्दाः सन्ति आसन्दः अस्ति आसन्दाः सन्ति अस्तु इदानीं कथासमयः अस्माकम् एका ज्येष्ठा कार्यकर्त्री आगतवती अस्ति विजी भगिनी सा इदानीं कथां कथयति अस्तु स्वागतं विजी भगिनी हरि ओम नमस्ते इदानीं एक कथां वदामि कथा आवश्यकी आं भगिनी आम् उत्तमम् एकः व्यापारी अस्ति व्यापारी किं करोति व्यापारी व्यापारं करोति सः व्यापारी करव्यजन व्यापारं करोति व्यापारी किं व्यापारं करोति करव्यजन व्यापारं करोति मार्गे गच्छति व्यापारी मार्गे गच्छति करव्यजनं विशेष करव्यजनम् अमूल्य करव्यजनं शब्दं करोति व्यापारी किं करोति शब्दं करोति गृहम् अस्ति गृहे माता अस्ति माता कुत्र अस्ति
गृहमस्ति माता गृहमस्ति गृहे अस्ति गृहं माता पश्यति माता पश्यति व्यापारी अस्ति व्यापारी शब्दं करोति माता पश्यति माता शृणोति शब्दं शृणोति माता आह्वयति व्यापारी आगच्छतु आह्वयति माता किं करोति आह्वयति माता आह्वयति व्यापारी आगच्छति व्यापारी आगच्छति माता पृच्छति माता पृच्छति हे व्यापारी एतस्य मूल्यं किम् एतस्य मूल्यं किम् व्यापारी वदति एतस्य मूल्यं 10 रूप्यकम् एतस्य मूल्यं 10 रूप्यकम् 10 रूप्यकम् एतस्य मूल्यं 20 रूप्यकाणि एतस्य मूल्यं 20 रूप्यकाणि 20 रूप्यकाणि 20 रूप्यकाणि 20 रुपीस् 20 रूप्यकाणि एतस्य मूल्यं 10 रूप्यकम् एतस्य मूल्यं 20 रूप्यकाणि एतस्य मूल्यं 1000 रूप्यकम् एतस्य मूल्यं 1000 रूप्यकम् माता पृच्छति एतस्य मूल्यं 10 रूप्यकम् एतस्य मूल्यं 1000 रूप्यकम् अधिकमस्ति करव्यजन व्यापारी वदति एतत् सामान्य करव्यजनम् एतत् सामान्य करव्यजनम् एतत् विशेष करव्यजनम् अमूल्य करव्यजनम् एतत् विशेष करव्यजनम् माता पृच्छति करव्यजनमस्ति एतस्य विशेषं किम् करव्यजन व्यापारी वदति उपयोगसमये नष्टं न भवति उपयोगसमये नष्टं न भवति उपयोगसमये नष्टं न भवति माता सत्यं वदति वा इति पृच्छति व्यापारी किं वदति आम् सत्यं वदामि उपयोगसमये नष्टं न भवति जीवनपर्यन्तं ग्यारण्टी अस्ति जीवनपर्यन्तं ग्यारण्टी अस्ति माता चिन्तयति एकवारम् इन्वेस्ट् अस्ति मम पुत्रः उपयोगं करोति पौत्रः उपयोगं करोति प्रपौत्रः उपयोगं करोति उत्तमविषयः जन परम्परा मम करव्यजनम् उपयोगं करोति माता चिन्तयति धनं ददाति माता 1000 रूप्यकं ददाति माता कति रूप्यकाणि ददाति 1000 रूप्यकाणि ददाति करव्यजन व्यापारी करव्यजनं ददाति माता करव्यजनं स्वीकरोति माता किं स्वीकरोति करव्यजनं स्वीकरोति गृहे पुत्रः अस्ति पुत्रः पृच्छति अस्माकं गृहे 10 करव्यजनानि सन्ति अस्माकं गृहे 10 करव्यजनानि सन्ति माता वदति एतत् सामान्य करव्यजनं न एतस्य विषयं भवान् न जानाति बहु उत्तम करव्यजनम् अमूल्य करव्यजनं विशेष करव्यजनम् अस्तु इति वदति गच्छति माता आसन्दे उपविशति माता कुत्र उपविशति आसन्दे उपविशति माता उपयोगं करोति माता किं करोति उपयोगं करोति एवम् उपयोगं करोति करव्यजनं नष्टं करव्यजनं भग्नं माता सन्तोषम् अनुभवति वा न दुःखम् अनुभवति कोपः आगच्छति माता कोपं करोति हे व्यापारी आगच्छतु आह्वयति माता आह्वयति करव्यजन व्यापारी आगच्छति करव्यजन व्यापारी पृच्छति किम् आवश्यकम् इतोपि एकम् आवश्यकं वा माता वदति एकमेव नष्टं मम धनं ददातु माता कोपं करोति करव्यजन व्यापारी वदति अम्बा एतस्य उपयोगं करोति वा भवती जानाति वा अहं जानामि एवं न एतत् सामान्य करव्यजनम् एवं विशेष करव्यजनं मुखम् अस्ति वा सर्वेषां कृते मुखम् अस्ति वा नास्ति वा मुखस्य पुरतः स्थापयतु एवं करोतु
करव्यजनं नष्टं भवति वा? न। अस्मिन् जन्मनि न अग्रिमजन्मनि अपि नष्टं न भवति। सः चतुरः व्यापारी अस्ति। सः चतुरः व्यापारी अस्ति। इदानीं कथा अवगतवन्तः? अर्थम् अवगच्छति वा? आम् आम् अर्थम् अवगच्छति। इदानीं दिनत्रयमेव वर्गः किल, सम्भाषणवर्गः दिनत्रयमेव। सर्वे किञ्चित् किञ्चित् अवगच्छति सम्भाषणम्, आं वा न वा? सर्वे अवगच्छन्ति। एतद् रहस्यमस्ति, संस्कृतस्य रहस्यं। देवानां समीपे शीघ्रम् आगच्छति। देवाः वयं सर्वे देवाः भगिनी। देवभाषा किल, मातृभाषा देवभाषा अस्ति। वयं सर्वे कोरोना काले अपि किं चिन्तयामः? संस्कृतं संस्कृतिः इति चिन्तयामः। अतः सुलभम् अस्ति। वयं सर्वे के भारतीयाः वा विदेशीयाः वा? वयं सर्वे भारतीयाः। वयं सर्वे भारतीयाः। भारतीयस्य एकैक रक्तकणे कणे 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 संस्कृतम् अस्ति। DNA परीक्षा करोति, संस्कृतं संस्कृतं संस्कृतम् इति एव आगच्छति। तादृश पुण्यभूम्या अस्माकं जन्म अस्ति। मुनिवराणां परम्परा अस्ति, ऋषिवराणां परम्परा अस्ति, वीराणां परम्परा अस्ति, सूराणां परम्परा अस्ति। संस्कृतं सुलभं भवति वा कष्टं भवति वा? सुलभमेव भवति। सुलभमेव भवति। बहु कष्टं नास्ति। कष्टं नास्ति। का इति पदं निष्कासयतु। का इति दूरं स्थापयतु। इष्टम् इष्टम् इष्टम्। एक अक्षरं चेञ्ज् करोति, कष्टमेव न भवति। अत्र अधिक श्रद्धा आवश्यकी, भक्तिः आवश्यकी। तावदेव निश्चयेन सर्वेषां कृते अतीव सरलं भवति। इदानीं कार्तिकेयन् महोदयः पाठयति। 10 वर्षपूर्वम् अहमपि न जानामि। इदानीं संस्कृतभारत्यां मम नाम अस्ति संस्कृतवायाडी। देवानां रहस्यं। यस्य स्पर्शनं करोति सा देवी भवति, यत्र स्पर्शनं करोति सः देवः भवति। अस्माकं यदा गृहे होमं कुर्मः, गणपति होमं कुर्मः वा न वा? तत्र होमकुण्डः अस्ति। होमकुण्डे अग्निकणः भवति। सायंकाले तस्य उपरि भस्मं भवति। आचार्यः किं करोति? अर्चकः स्वीकरोति, उत्कारं करोति, भस्मं गच्छति, अग्निकणं दृश्यते। एवं एतदेव वीडिके महोदय कार्तिकेयन् जी कृतवन्तः अस्ति। भवन्तः मनसि संस्कृतम् इति अग्निकणः पूर्वजानां स्थापितमस्ति, परम्परा सहितं स्थापितमस्ति। सः आगत्य मम नाम इति यदा पाठयति, भवन्तः मनसि स्वयं प्रकाशः आगच्छति। एतत् अतीव सरलकार्यं। वयं विषयद्वयमेव। यदा स्नानसमयः अस्ति, पूजा समयः अस्ति, पूजा पुष्पं स्थापयामि, क्षदां स्थापयामि, कुङ्कुमं स्थापयामि, अलङ्कारं करोमि इति चिन्तनम् आगच्छति वा न वा? संस्कृतभाषया चिन्तयतु। संस्कृतभाषया चिन्तयतु। पूजा प्रकोष्ठे 5 निमिषं श्रद्धया प्रार्थना समये संस्कृतेन चिन्तयतु। अस्माकं एकमासाभ्यन्तरे सम्भाषणम् आगच्छति। सर्वे रात्रि समये निद्रां कुर्वन्ति वा न वा? कुर्वन्ति वा? स्वप्ने अपि संस्कृतम् आगच्छति। समये स्वप्ने कति व्यजनानि सन्ति? 1 2 3 4 5 5 व्यजनानि सन्ति। गृहे पात्राणि कति सन्ति? 10 पात्राणि सन्ति। मम कपाटिकायां 10 शाटिकाः न 20 शाटिकाः सन्ति। गणना एव आगच्छति। कारणं देवभाषा अस्ति। देवः सर्वदा अलर्ट् भवति, जागरूकतया भवति, अलर्ट् भवति। यदा आवश्यकं तदा जागरणं करोति, यदा आवश्यकं शीघ्रम् अलर्ट् भवति। एतत् दैवगुणम् अस्ति। भाषा देवभाषा अस्ति। अतः निश्चयेन ग्यारण्टीड् अस्ति। एतादृश विशेष करव्यजनं न। अस्माकं संस्कृत
परम्परा एतादृशमस्ति, सामान्यमस्ति, बहु सामान्यमस्ति। अस्माकं परम्परा सामान्यमस्ति। अत्र कार्यम् असामान्यकार्यं भवति, अनकम्पेरेबल भवति, कम्पैशबल भवति, कम्पेरेबल अनकम्पेरेबल भवति। अतः भारतस्य भाषा मम भाषा, मम कुटुम्बस्य भाषा, मम समाजस्य भाषा इति चिन्तयति तदा एवं चिन्तयति निश्चयेन अस्माकं भाग्यमेव। संस्कृतकुटुम्बं प्रति आगतवन्तः भवन्तः सर्वेभ्यः अपि स्वागतम्। एतस्य अनुवर्तनं करोतु, कण्टिन्यूटी करोतु। भाग्यशालिनः एव अत्र आगच्छन्ति। अतः भवन्तः सर्वे भाग्यशालिनः। एतावता मित्राणि प्राप्तम् अद्य मम कृते अपि महाभाग्यमस्ति इति महोदयस्य अनुग्रहेण एव वयं सर्वे अस्माकं भाग्यं। भवती आगतवती, अत्र कथाम् उक्तवती, महान् सन्तोषः भगिनी। बहु उत्तमं, बहु उत्तमं, सम्यक्। बहु सम्यक्। शुभदिनं। धन्यवादः। धन्यवादः भगिनी। एकवारं पश्यामः वयं किं किं पठितवन्तः इति। किञ्चित् शब्दः श्रूयते। आरम्भे वयं किं पठितवन्तः? मम नाम परिचयः, मम नाम, भवतः नाम किं, भवत्याः नाम किम्। अन्य कोऽपि न वदतु, अहमेव वदामि इदानीम्। अनन्तरं वयं पठितवन्तः सः कः, अनन्तरं सा का, तत् किम्, एषः कः, एषा का, एतत् किम्। अनन्तरम् अहं कार्तिकेय, अहं। भवान् कः, भवान् छात्रः, भवान् संस्कृतप्रियः, भवती का। अनन्तरम् आम् पुष्पं वा, आं पुष्पं, पुस्तकं वा, आं पुस्तकं, व्यजनं वा, न व्यजनं न, आं न वा। अनन्तरम् अस्ति, पुस्तकम् अस्ति, पुस्तकं। जलं, चषकः अस्ति, जलं नास्ति, अस्ति नास्ति। अनन्तरम् अत्र अस्ति, तत्र अस्ति, अन्यत्र अस्ति, सर्वत्र अस्ति, कुत्र अस्ति, वयं पठितवन्तः। अनन्तरं तस्य नाम सुरेशः, एतस्य नाम गणेशः, तस्याः नाम रमा, एतस्याः नाम उमा, बालकस्य नाम विघ्नेशः, बालिकायाः नाम पूर्णा, पुस्तकस्य नाम रामायणं, मन्दिरस्य नाम शिवमन्दिरम्। एतत् सर्वं वयं पठितवन्तः। अनन्तरं क्रियापदमपि वयं पठितवन्तः। बालकः गच्छति, बालकः, बालिका आगच्छति, पुरुषः पठति, अध्यापिका पाठयति। एतदपि वयं पठितवन्तः। अनन्तरं संख्या अपि वयं पठितवन्तः। 1 2 3 संख्यां वयं पठितवन्तः। किञ्चित् इतोपि अग्रे पठामः। अनन्तरं समयं वयं पठितवन्तः। 5 वादनं, सपादपञ्चवादनं, सार्धपञ्चवादनम् इति तदपि वयं पठितवन्तः। अनन्तरम् अद्य वयं किं पठितवन्तः? सः बालकः, सः शिलाखण्डः, अनन्तरं ते शिलाखण्डाः, ते के, ते शिलाखण्डाः। अनन्तरं सा महिला, सा का, सा महिला, सा स्थालिका, सा का, सा स्थालिका, ताः काः, ताः काः, ताः स्थालिकाः, ताः महिलाः, ताः गृहिण्यः, ताः काः, ताः गृहिण्यः। एतत् सर्वं वयं पठितवन्तः। अनन्तरं बालकः, बालकाः, पर्वतः, पर्वताः, सुधाखण्डः, सुधाखण्डाः, स्थालिका, स्थालिकाः, मापिका, मापिकाः, सान्द्रमुद्रिका, सान्द्रमुद्रिकाः। अनन्तरं कूपी, कूप्यः, नदी, नद्यः। अनन्तरम् अत्र पुस्तकं, पुस्तकानि, कङ्कतं, कङ्कतानि, करव्यजनं, करव्यजनानि, कार्यानं, कार्यानानि। एतदपि वयं पठितवन्तः। अनन्तरं ते के, ताः काः, तानि कानि, एतानि कानि, एते के, एताः काः।
एतदपि वयं पठितवन्तः। अनन्तरं भवान् भवन्तः, भवान् गच्छति, भवान् वैद्यः, भवान् वैद्यः, भवन्तः वैद्याः, भवती गृहिणी, भवती गृहिणी, भवत्यः गृहिण्यः। अनन्तरं पुस्तकम् अस्ति, पुस्तकानि सन्ति, स्यूतः अस्ति, स्यूताः सन्ति, कण्डोलः अस्ति, कण्डोलाः सन्ति, पत्रिका अस्ति, पत्रिकाः सन्ति। यावत् पर्यन्तं वयं पठितवन्तः। बहु अधिक अहं प्रेषितवान् अपि अस्मि वीडियोस्, पुनस्मारणं कुर्वन्तु, शीघ्रमेव भाषा भवति। वयं सर्वे तादृशमेव कृत्वा आगतवन्तः। यदा इदानीं विजि भगिनी उक्तवती, यदा सा अत्र आगतवती मुखे एकवाक्यमपि न आसीत्। इदानीं सा स्वयं वदति, सा वायाडि एव संस्कृतेन सहजतया वदति। वयं सर्वे वदामः। अस्तु, इदानीं स्थगयामः, समयः अभवत्। अहं शान्तिमन्त्रं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।